सति आचार्यस्य गमने कदाचिन्मुक्तिदायकं काशीक्षेत्रं प्रति सह गौर्या मार्गेषु शङ्करम् अन्त्यवेशधरं दृष्ट्वा गच्छ गच्छ इति अब्रवीत्। शङ्करः सोऽपि चाण्डालः तं पुनः प्राह शङ्करम् अन्नमयाद् अन्नमयम् अथवा चैतन्यमेव चैतन्यात्। हे द्विजवर, दूरीकर्तुं वाञ्छसि किं ब्रूहि गच्छ गच्छेति। किं गङ्गाम्बुनिबिम्बितेऽम्बरमणौ चाण्डालवाटीपयः पूरे चान्तरमस्ति काञ्चन घटे मृत्कुम्भयोर्वाम्बरे प्रत्यग्वस्तुनि निस्तरङ्गसहजानन्दावबोधाम्बुदौ विप्रोऽयं श्वपचोऽयमित्यपि महान् कोऽयं विभेदभ्रमः। शङ्कर उवाच जाग्रत्स्वप्नसुषुप्तिषु स्फुटतरा या संविदुजृम्भते या ब्रह्मादिपिपीलिकान्ततनुषु प्रोता जगत्साक्षिणी सैवाहं न च दृश्यवस्त्विति दृढप्रज्ञास्ति यस्यापि चेत् चाण्डालोऽस्तु स तु द्विजोऽस्तु गुरुरित्येषा मनीषा मम। ब्रह्मैहाहमिदं जगच्च सकलं चिन्मात्रविस्तारितम् ब्रह्मैवाहमिदं जगच्च सकलं चिन्मात्रविस्तारितम् सर्वं चैतदविद्यया त्रिगुणया शेषं मया कल्पितम् इत्थं यस्य दृढामतिः सुखतरे नित्ये परे निर्मले चाण्डालोऽस्तु स तु द्विजोऽस्तु गुरुरित्येषा मनीषा मम। शश्वन्नश्वरमेव विश्वमखिलं निश्चित्य वाचा गुरोः नित्यं ब्रह्म निरन्तरं विमृशता निर्व्याजशान्तात्मना भूतं भावि च दुष्कृतं प्रदहता संविन्मये पावके प्रारब्धाय समर्पितं स्ववपुः इत्येषा मनीषा मम। या तिर्यं नरदेवतादिभिः अहमित्यन्तस्फुटा गृह्यते यद्भासा हृदयाक्षदेहविषयाः भान्ति स्वतोच्चेतनाः तां भास्यै पिहितार्कमण्डलनिभां स्फूर्तिं सदा भावयन् योगी निर्वृतमानसो हि गुरुः इत्येषा मनीषा मम। यत्सौख्याम्बुधिलेशलेशत इमे शक्रादायो निर्वृता यच्चित्ते नितरां प्रशान्तकलने लब्धा मुनिर्निर्वृतः यस्मिन् नित्यसुखाम्बुधौ गलितधीः ब्रह्मैव न ब्रह्मवित् यः कश्चित् स सुरेन्द्रवन्दितपदो नूनं मनीषा मम।